पञ्चामृतस्नानमन्त्राः अथ क्षीरस्नानम् ॐ आप्याजस्व समेतु ते विश्वं भवामादस्य संगते ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय नमो नमः भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः शुद्धोदकस्नानं समर्पयामि अथ दधिस्नानम् ॐ दधिक्राम्णो अकारिशं जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्प्रण आयोगं शिकारिषत् दधिस्नानं समर्पयामि अथ शुद्धोदकस्नानम् वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः समर्पयामि अथ आद्यस्नानम् ॐ शुक्रमसि ज्योतिरसि तेजोऽसि देवो वस्सवितोत्पघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यो शुद्धोदकस्नानं समर्पयामि अथ पञ्चन्त्वगुंहसः अथ गन्धोदकस्नानम् गन्धद्वारान्दुराधर्षान् ₹20 पर डे से कम में 1 करोड़ का इंतजाम हो कन्या महादानम् एकबिल्वं शिवार्पणम् एकबिल्वं शिवार्पणम् अन्नदान सहस्रेषु एकबिल्वं शिवार्पणम् एकबिल्वं शिवार्पणम् कोटिकन्या महादानम् तिलपर्वतं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवदर्शनम् प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् इन्दुवारे व्रतं स्थित्वा एकबिल्वं शिवार्पणम्